ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता दशमोऽध्यायः। दशमोऽध्यायः। विभूतियोगः। विभूतियोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। भूय एव महाबाहो। भूय एव महाबाहो। शृणु मे परमं वचः। शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय। यत्तेऽहं प्रीयमाणाय। वक्ष्यामि हितकाम्यया। वक्ष्यामि हितकाम्यया। भूय एव महाबाहो शृणु मे परमं वचः। भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुः सुरगणाः। न मे विदुः सुरगणाः। प्रभवन्न महर्षयः। प्रभवन्न महर्षयः। अहमादिर्हि देवानाम्। अहमादिर्हि देवानाम्। महर्षीणां च सर्वशः। महर्षीणां च सर्वशः। न मे विदुः सुरगणाः प्रभवन्न महर्षयः। न मे विदुः सुरगणाः प्रभवन्न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। न मे विदुः सुरगणाः प्रभवन्न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। न मे विदुः सुरगणाः प्रभवन्न महर्षयः। अहमादिर्हि देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च। यो मामजमनादिं च। वेत्ति लोकमहेश्वरम्। वेत्ति लोकमहेश्वरम्। असम्मूढः समर्थ्येषु। असम्मूढः समर्थ्येषु। सर्वपापैः प्रमुच्यते। सर्वपापैः प्रमुच्यते। यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः। बुद्धिर्ज्ञानमसम्मोहः। क्षमा सत्यं दमः शमः। क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावो। सुखं दुःखं भवो भावो भयं च भयमेव च भयं च भयमेव च। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावो भयं च भयमेव च। सुखं दुःखं भवो भावो भयं च भयमेव च। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावो भयं च भयमेव च। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः। सुखं दुःखं भवो भावो भयं च भयमेव च। अहिंसा समता तुष्टिः। अहिंसा समता तुष्टिः। तपोदानं यशो यशः। तपोदानं यशो यशः। भवन्ति भावा भूतानां। भवन्ति भावा भूतानां। मत्त एव पृथग्विधाः। मत्त एव पृथग्विधाः। अहिंसा समता तुष्टिः तपोदानं यशो यशः। अहिंसा समता तुष्टिः तपोदानं यशो यशः। भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। अहिंसा समता तुष्टिः तपोदानं यशो यशः। भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। अहिंसा समता तुष्टिस्तपोदानं यशो यशः। भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। महर्षयः सप्त पूर्वे। महर्षयः सप्त पूर्वे। चत्वारो मनवस्तथा। चत्वारो मनवस्तथा। मद्भावा मानसा जाता। मद्भावा मानसा जाता। एषा लोक इमाः प्रजाः। एषा लोक इमाः प्रजाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा। मद्भावा मानसा जाता एषा लोक इमाः प्रजाः। मद्भावा मानसा जाता एषा लोक इमाः प्रजाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा। मद्भावा मानसा जाता एषा लोक इमाः प्रजाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा। मद्भावा मानसा जाता एषा लोक इमाः प्रजाः। एतां विभूतिं योगं च। एतां विभूतिं योगं च। मम यो वेत्ति तत्त्वतः। मम यो वेत्ति तत्त्वतः। सोऽविकम्पेन योगेन। सोऽविकम्पेन योगेन। युज्यते नात्र संशयः। युज्यते नात्र संशयः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। सोऽविकम्पेन योगेन युज्यते नात्र संशयः। सोऽविकम्पेन योगेन युज्यते नात्र संशयः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। तत्त्वतः। सोऽविकम्पेन योगेन युज्यते नात्र संशयः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो। अहं सर्वस्य प्रभवो। मत्तः सर्वं प्रवर्तते। मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते माम्। इति मत्वा भजन्ते माम्। बुधा भावसमन्विताः। बुधा भावसमन्विताः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते मां बुधा भावसमन्विताः। इति मत्वा भजन्ते मां बुधा भावसमन्विताः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते मां बुधा भावसमन्विताः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते मां बुधा भावसमन्विताः। मच्चित्ता मद्गतप्राणा। मच्चित्ता मद्गतप्राणा। बोधयन्तः परस्परम्। बोधयन्तः परस्परम्। कथयन्तश्च मां नित्यम्। कथयन्तश्च मां नित्यम्। तुष्यन्ति च रमन्ति च। तुष्यन्ति च रमन्ति च। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम्। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम्। कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम्। कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परम्। कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां। तेषां सततयुक्तानां। भजतां प्रीतिपूर्वकम्। भजतां प्रीतिपूर्वकम्। ददामि बुद्धियोगन्तम्। ददामि बुद्धियोगन्तम्। येन मामुपयान्ति ते। येन मामुपयान्ति ते। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम्। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम्। ददामि बुद्धियोगन्तं येन मामुपयान्ति ते। ददामि बुद्धियोगन्तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थम्। तेषामेवानुकम्पार्थम्। अहमज्ञानजन्तमः। अहमज्ञानजन्तमः। नाशयाम्यात्मभावस्थो। नाशयाम्यात्मभावस्थो। ज्ञानदीपेन भास्वता। ज्ञानदीपेन भास्वता। तेषामेवानुकम्पार्थमहमज्ञानजन्तमः। तेषामेवानुकम्पार्थमहमज्ञानजन्तमः। नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। तेषामेवानुकम्पार्थमहमज्ञानजन्तमः। नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। तेषामेवानुकम्पार्थमहमज्ञानजन्तमः। नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच। अर्जुन उवाच। परं ब्रह्म परं धाम। परं ब्रह्म परं धाम। पवित्रं परमं भवान्। पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यम्। पुरुषं शाश्वतं दिव्यम्। आदिदेवमजं विभुम्। आदिदेवमजं विभुम्। परं ब्रह्म परं धाम पवित्रं परमं भवान्। परं ब्रह्म परं धाम पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। परं ब्रह्म परं धाम पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। परं ब्रह्म परं धाम पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। आहुस्त्वा ऋषयः सर्वे। आहुस्त्वा ऋषयः सर्वे। देवर्षिर्नारदस्तथा। देवर्षिर्नारदस्तथा। असितो देवलो व्यासः। असितो देवलो व्यासः। स्वयं चैव ब्रवीषि मे। स्वयं चैव ब्रवीषि मे। आहुस्त्वा ऋषयः सर्वे देवर्षिर्नारदस्तथा। आहुस्त्वा ऋषयः सर्वे देवर्षिर्नारदस्तथा। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। आहुस्त्वा ऋषयः सर्वे देवर्षिर्नारदस्तथा। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। आहुस्त्वा ऋषयः सर्वे देवर्षिर्नारदस्तथा। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतदृतं मन्ये। सर्वमेतदृतं मन्ये। यन्मां वदसि केशव। यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिम्। न हि ते भगवन् व्यक्तिम्। विदुर्देवा न दानवाः। विदुर्देवा न दानवाः। सर्वमेतदृतं मन्ये यन्मां वदसि केशव। सर्वमेतदृतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः। सर्वमेतदृतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः। सर्वमेतदृतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः। स्वयमेवात्मनात्मानम् स्वयमेवात्मनात्मानम् वेत्तत्वं पुरुषोत्तम वेत्तत्वं पुरुषोत्तम भूतभावन भूतेश भूतभावन भूतेश देवदेव जगत्पते देवदेव जगत्पते। स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते भूतभावन भूतेश देवदेव जगत्पते। स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते। स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते। वक्तुमर्हस्य शेषेण वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् याभिर्विभूतिभिर्लोकान् इमां त्वं व्याप्य तिष्ठसि इमां त्वं व्याप्य तिष्ठसि। वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकानिमां त्वं व्याप्य तिष्ठसि याभिर्विभूतिभिर्लोकानिमां त्वं व्याप्य तिष्ठसि। वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकानिमां त्वं व्याप्य तिष्ठसि। वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकानिमां त्वं व्याप्य तिष्ठसि। कथं विद्यामहै योगिन् कथं विद्यामहै योगिन् त्वां सदा परिचिन्तयन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया चिन्त्योऽसि भगवन्मया। कथं विद्यामहै योगिस्त्वां सदा परिचिन्तयन् कथं विद्यामहै योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। कथं विद्यामहै योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। कथं विद्यामहै योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। विस्तरेणात्मनो योगम् विस्तरेणात्मनो योगम् विभूतिं च जनार्दन विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् शृण्वतो नास्ति मे मृतम्। विस्तरेणात्मनो योगं विभूतिं च जनार्दन विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। विस्तरेणात्मनो योगं विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। विस्तरेणात्मनो योगं विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। भगवानुवाच। श्रीभगवानुवाच। हन्त ते कथयिष्यामि। हन्त ते कथयिष्यामि। दिव्या ह्यात्मविभूतयः। दिव्या ह्यात्मविभूतयः। प्राधान्यतः कुरु श्रेष्ठ। प्राधान्यतः कुरु श्रेष्ठ। नास्त्यन्तो विस्तरस्य मे। नास्त्यन्तो विस्तरस्य मे। हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः। हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः। प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः। प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः। प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। अहमात्मा गुडाकेश। अहमात्मा गुडाकेश। सर्वभूताशयस्थितः। सर्वभूताशयस्थितः। अहमादिश्च मध्यं च। अहमादिश्च मध्यं च। भूतानामन्त एव च। भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः। अहमात्मा गुडाकेश सर्वभूताशयस्थितः। अहमादिश्च मध्यं च भूतानामन्त एव च। अहमादिश्च मध्यं च भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः। अहमादिश्च मध्यं च भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः। अहमादिश्च मध्यं च भूतानामन्त एव च। आदित्यानामहं विष्णुः। आदित्यानामहं विष्णुः। ज्योतिषां रविरंशुमान्। ज्योतिषां रविरंशुमान्। मरीचिर्मरुतामस्मि। मरीचिर्मरुतामस्मि। नक्षत्राणामहं शशी। नक्षत्राणामहं शशी। आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान्। आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान्। मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी। मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी। आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान्। मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी। आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान्। मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी। वेदानां सामवेदोऽस्मि। वेदानां सामवेदोऽस्मि। देवानामस्मि वासवः। देवानामस्मि वासवः। इन्द्रियाणां मनश्चास्मि। इन्द्रियाणां मनश्चास्मि। भूतानामस्मि चेतना। भूतानामस्मि चेतना। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः। इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना। इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः। इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः। इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना। रुद्राणां शङ्करश्चास्मि। रुद्राणां शङ्करश्चास्मि। वित्तेशो यक्षरक्षसाम्। वित्तेशो यक्षरक्षसाम्। वसूनां पावकश्चास्मि। वसूनां पावकश्चास्मि। मेरुशिखरिणामहम्। मेरुशिखरिणामहम्। रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसाम्। रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसाम्। वसूनां पावकश्चास्मि मेरुशिखरिणामहम्। वसूनां पावकश्चास्मि मेरुशिखरिणामहम्। रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसाम्। वसूनां पावकश्चास्मि मेरुशिखरिणामहम्। रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसाम्। वसूनां पावकश्चास्मि मेरुशिखरिणामहम्। पुरोधसां च मुख्यं माम्। पुरोधसां च मुख्यं माम्। विद्धि पार्थ बृहस्पतिम्। विद्धि पार्थ बृहस्पतिम्। सेनानीनामहं स्कन्दः। सेनानीनामहं स्कन्दः। सरसामस्मि सागरः। सरसामस्मि सागरः। पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम्। पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम्। सेनानीनामहं स्कन्दः सरसामस्मि सागरः। सेनानीनामहं स्कन्दः सरसामस्मि सागरः। पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम्। सेनानीनामहं स्कन्दः सरसामस्मि सागरः। पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम्। सेनानीनामहं स्कन्दः सरसामस्मि सागरः। महर्षीणां भृगुरहम्। महर्षीणां भृगुरहम्। गिरामस्म्येकमक्षरम्। गिरामस्म्येकमक्षरम्। यज्ञानां जपयज्ञोऽस्मि। यज्ञानां जपयज्ञोऽस्मि। स्थावराणां हिमालयः। स्थावराणां हिमालयः। महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम्। महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम्। यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम्। यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम्। यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। अश्वत्थः सर्ववृक्षाणाम्। अश्वत्थः सर्ववृक्षाणाम्। देवर्षीणां च नारदः। देवर्षीणां च नारदः। गन्धर्वाणां चित्ररथः। गन्धर्वाणां चित्ररथः। सिद्धानां कपिलो मुनिः। सिद्धानां कपिलो मुनिः। अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः। अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः। गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः। गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः। गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। उच्चैःश्रवसमश्वानाम्। उच्चैःश्रवसमश्वानाम्। विद्धि माममृतोद्भवम्। विद्धि माममृतोद्भवम्। ऐरावतं गजेन्द्राणाम्। ऐरावतं गजेन्द्राणाम्। नराणां च नराधिपम्। नराणां च नराधिपम्। उच्चैःश्रवसमश्वानां विद्धि माममृतोद्भवम्। उच्चैःश्रवसमश्वानां विद्धि माममृतोद्भवम्। ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। उच्चैःश्रवसमश्वानां विद्धि माममृतोद्भवम्। ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। उच्चैःश्रवसमश्वानां विद्धि माममृतोद्भवम्। ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। आयुधानामहं वज्रम्। आयुधानामहं वज्रम्। धेनूनामस्मि कामधुक्। धेनूनामस्मि कामधुक्। प्रजनश्चास्मि कन्दर्पः। प्रजनश्चास्मि कन्दर्पः। सर्पाणामस्मि वासुकिः। सर्पाणामस्मि वासुकिः। आयुधानामहं वज्रं धेनूनामस्मि कामधुक्। आयुधानामहं वज्रं धेनूनामस्मि कामधुक्। प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः। प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः। आयुधानामहं वज्रं धेनूनामस्मि कामधुक्। प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः। आयुधानामहं वज्रं धेनूनामस्मि कामधुक्। प्रजनस्यास्मि कन्दर्पः सर्पाणामस्मि वासुकिः। अनन्तश्चास्मि नागानाम्। अनन्तश्चास्मि नागानाम्। वरुणो यादसामहम्। वरुणो यादसामहम्। पितॄणामर्यमा चास्मि। पितॄणामर्यमा चास्मि। रिपीट्। पितॄणामर्यमा चास्मि। पितॄणामर्यमा चास्मि। यमः संयमतामहम्। यमः संयमतामहम्। अनन्तश्चास्मि नागानां वरुणो यादसामहम्। अनन्तश्चास्मि नागानां वरुणो यादसामहम्। पितॄणामर्यमा चास्मि यमः संयमतामहम्। पितॄणामर्यमा चास्मि यमः संयमतामहम्। अनन्तश्चास्मि नागानां वरुणो यादसामहम्। पितॄणामर्यमा चास्मि यमः संयमतामहम्। अनन्तश्चास्मि नागानां वरुणो यादसामहम्। पितॄणामर्यमा चास्मि यमः संयमतामहम्। प्रह्लादश्चास्मि दैत्यानाम्। प्रह्लादश्चास्मि दैत्यानाम्। कालः कलयतामहम्। कालः कलयतामहम्। मृगाणां च मृगेन्द्रोऽहम्। मृगाणां च मृगेन्द्रोऽहम्। वैनतेयश्च पक्षिणाम्। वैनतेयश्च पक्षिणाम्। प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम्। प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम्। मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणाम्। मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणाम्। प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम्। मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणाम्। प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम्। मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणाम्। पवनः पवतामस्मि। पवनः पवतामस्मि। रामः शस्त्रभृतामहम्। रामः शस्त्रभृतामहम्। झषाणां मकरश्चास्मि। झषाणां मकरश्चास्मि। स्रोतसामस्मि जाह्नवी। स्रोतसामस्मि जाह्नवी। पवनः पवतामस्मि रामः शस्त्रभृतामहम्। पवनः पवतामस्मि रामः शस्त्रभृतामहम्। झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी। झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी। पवनः पवतामस्मि रामः शस्त्रभृतामहम्। झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी। पवनः पवतामस्मि रामः शस्त्रभृतामहम्। झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी। सर्गाणामादिरन्तश्च। सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानाम् अध्यात्मविद्या विद्यानाम् वादः प्रवदतामहम् सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो अहमेवाक्षयः कालो धाताहं विश्वतो मुखः दाताहं विश्वतो मुखः अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः अहमेवाक्षयः कालो धाताहं विश्वतो मुखः अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् उद्भवश्च भविष्यताम् कीर्तिः श्रीर्वाक् च नारीणाम् कीर्तिः श्रीर्वाक् च नारीणाम् स्मृतिर्मेधा धृतिक्षमा स्मृतिर्मेधा धृतिक्षमा मृत्युः सर्वहरश्चाहमुद्भवश्च भविष्यताम् मृत्युः सर्वहरश्चाहमुद्भवश्च भविष्यताम् कीर्तिः श्रीर्वाक् च नारीणाम् स्मृतिर्मेधा धृतिक्षमा कीर्तिः श्रीर्वाक् च नारीणाम् स्मृतिर्मेधा धृतिक्षमा मृत्युः सर्वहरश्चाहमुद्भवश्च भविष्यताम् कीर्तिः श्रीर्वाक् च नारीणाम् स्मृतिर्मेधा धृतिक्षमा मृत्युः सर्वहरश्चाहमुद्भवश्च भविष्यताम् कीर्तिः श्रीर्वाक् च नारीणाम् स्मृतिर्मेधा धृतिक्षमा बृहत्साम तथा साम्नाम् बृहत्साम तथा साम्नाम् गायत्री छन्दसामहम् गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः ऋतूनां कुसुमाकरः बृहत्साम साम तथा साम्नां गायत्री छन्दसामहम्। बृहत्साम तथा साम्नां गायत्री छन्दसामहम्। मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः। मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः। बृहत्साम तथा साम्नां गायत्री छन्दसामहम्। मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः। बृहत्साम तथा साम्नां गायत्री छन्दसामहम्। मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः। द्यूतं छलयतामस्मि। द्यूतं छलयतामस्मि। तेजस्तेजस्विनामहम्। तेजस्तेजस्विनामहम्। जयोऽस्मि व्यवसायोऽस्मि। जयोऽस्मि व्यवसायोऽस्मि। सत्त्वं सत्त्ववतामहम्। सत्त्वं सत्त्ववतामहम्। द्यूतं छलयतामस्मि तेजस्तेजस्विनामहम्। द्यूतं छलयतामस्मि तेजस्तेजस्विनामहम्। जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम्। जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम्। द्यूतं छलयतामस्मि तेजस्तेजस्विनामहम्। जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम्। द्यूतं छलयतामस्मि तेजस्तेजस्विनामहम्। जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम्। वृष्णीनां वासुदेवोऽस्मि। वृष्णीनां वासुदेवोऽस्मि। पाण्डवानां धनञ्जयः। पाण्डवानां धनञ्जयः। मुनीनामप्यहं व्यासः। मुनीनामप्यहं व्यासः। कवीनामुशना कविः। कवीनामुशना कविः। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः। मुनीनामप्यहं व्यासः कवीनामुशना कविः। मुनीनामप्यहं व्यासः कवीनामुशना कविः। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः। मुनीनामप्यहं व्यासः कवीनामुशना कविः। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः। मुनीनामप्यहं व्यासः कवीनामुशना कविः। दण्डो दमयतामस्मि। दण्डो दमयतामस्मि। नीतिरस्मि जिगीषताम्। नीतिरस्मि जिगीषताम्। मौनं चैवास्मि गुह्यानाम्। मौनं चैवास्मि गुह्यानाम्। ज्ञानं ज्ञानवतामहम्। ज्ञानं ज्ञानवतामहम्। दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम्। दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम्। मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्। मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्। दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम्। मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्। दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम्। मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्। यच्चापि सर्वभूतानां यच्चापि सर्वभूतानां बीजं तदहमर्जुन बीजं तदहमर्जुन। न तदस्ति विना यत् स्यात् न तदस्ति विना यत् स्यात्। मया भूतं चराचरम् मया भूतं चराचरम्। यच्चापि सर्वभूतानां बीजं तदहमर्जुन यच्चापि सर्वभूतानां बीजं तदहमर्जुन। न तदस्ति विना यत् स्यान् मया भूतं चराचरम् न तदस्ति विना यत् स्यान् मया भूतं चराचरम्। यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यान् मया भूतं चराचरम्। यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यान् मया भूतं चराचरम्। नान्तोऽस्ति मम दिव्यानां नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप विभूतीनां परन्तप। एष तोद्देशतः प्रोक्तो एष तोद्देशतः प्रोक्तो विभूतेर्विस्तरो मया विभूतेर्विस्तरो मया। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप। एष तोद्देशतः प्रोक्तो विभूतेर्विस्तरो मया एष तोद्देशतः प्रोक्तो विभूतेर्विस्तरो मया। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तोद्देशतः प्रोक्तो विभूतेर्विस्तरो मया। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तोद्देशतः प्रोक्तो विभूतेर्विस्तरो मया। यद्यद्विभूतिमत्सत्त्वम् यद्यद्विभूतिमत्सत्त्वम् श्रीमदूर्जितमेव वा श्रीमदूर्जितमेव वा। तत्तदेवावगच्छत्वम् तत्तदेवावगच्छत्वम् मम तेजोंशसम्भवम् मम तेजोंशसम्भवम्। यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा। तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम्। यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम्। यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम्। अथवा बहुनैतेन अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। किं ज्ञातेन तवार्जुन। विष्टभ्याहमिदं कृत्स्नम्। विष्टभ्याहमिदं कृत्स्नम्। एकांशेन स्थितो जगत्। एकांशेन स्थितो जगत्। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। विष्टभ्याहमिदं कृत्स्नमेकांशेन स्थितो जगत्। विष्टभ्याहमिदं कृत्स्नमेकांशेन स्थितो जगत्। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। विष्टभ्याहमिदं कृत्स्नमेकांशेन स्थितो जगत्। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। विष्टभ्याहमिदं कृत्स्नमेकांशेन स्थितो जगत्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु। ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। विभूतियोगो नाम दशमोऽध्यायः।